अथ 43 सिंहराशेः मघानक्षत्रस्य चतुर्थचरणम्। शिव उवाच काञ्चीपुर्यां महादेवी वैश्यो एको वसत्पुरा मकरन्दैति ख्यातस्तस्य स्त्रीपालिका शुभा अश्वादिविक्रयं देवी गजपक्ष्यादिकं तथा प्रत्यहं क्रियते देवी बहुद्रव्यं च सञ्चितम् न देवान् मन्यते देवी पितॄनैव च मन्यते गते बहुदिने देवी पित्रोश्च मरणं ततः तयो श्राद्धं न करोत्स कृपणत्वात् ततः प्रिये ततो बहुदिने जाते वृद्धे सति वरानने मरणं तस्य वै जातं वैश्यस्य कृपणस्य च यमाज्ञया तु दूतेन कुम्भीपाके सुदारुणे निक्षिप्तशृङ्खलैर्बद्ध्वा युगपञ्चदशं तथा भुक्त्वा नरकजद्दुःखं महाकृमिसमाकुलं नरकानिसृतो देवी महिषत्वं ततो लभत् पुनर्वैयाघ्रयोनिश्च मूषयोनिस्ततोऽभवत् काकयोनिस्ततो भुक्त्वा गजयोनिस्ततोऽभवत् शुभे देशे विशालाक्षी धनधान्यसमन्वितः व्याधिग्रस्तो भवद्देवी पुत्रकन्या विवर्जितः काकवन्ध्या भवे नारी मृतवत्सा ह्यपुत्रिणी पूर्वजन्मकृतं पापं यतः शान्तिमवाप्नुयात् तत्सर्वं शृणु मे देवी विस्तरेण समन्वितं प्रयागे नियतस्नानं प्रतिमाघं भवेद्यदा गायत्री जातवेदाभ्यां दशायुतजपं तथा भूमिदानं च वै कृत्वा ततः पुत्रः प्रजायते वन्द्यात्वं शमनं याति काकवन्ध्यात्वशाम्यति मृतवत्सा लभेत् पुत्रं चिरञ्जीविनमुत्तमं सर्वे रोगाक्षयं यान्ति नात्र कार्या विचारणा इति 43